दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे पद्मपादो विश्वरूपः हस्तामलगत्रोटगौ अद्वैतदीक्षा गुरवः साचार्याः पञ्चपान्तु माम् अद्य शङ्कराचार्य जयन्ती अपि वर्तते। शास्त्रेषु एवं लिखितं गुरुषु मर्त्यबुद्धिः न करणीयम्। तो यदस्माभिः जयन्ती मन्यते निर्वाणदिवसः मन्यते तत् मर्त्यबुद्धिरेव तावत् अन्यत् किमपि रामसलाई महाभाग जी स्वामिपदा जी तद् अहमेव सः इति उक्तं स्वामिपदा। तत्र गुरुणा स्वामिपदा जी कालेन न मच्छेदात् सः ईश्वरः पूर्वेषाम् अपि गुरुः कालेन न मच्छेदात् त्रैकालिक बाध्यत्वाभावात् गुरोः जयन्ती निर्वाण दिवसः इत्यादि समारोहः मन्ये लौकिकानां कृते जी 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 शिष्याणां कृते तु तैः आचार्यैः यद्ब्रह्म यत्तत्त्वमुपदिष्टं स्वात्माभेदेन यद्ग्राहितं तदेव तेषां रूपः। तत् जनिमृतिः नास्ति। अवधूतगीतायां वर्तते कथं रोदिसि हे चित्त कथं रोदिसि रे चित्त जन्म मृत्यु न ते न मे। जी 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 स्वामिपदा स्वामिपदा श्रीमद्भागवतेऽपि सुदाम्नः चरित्रमादाय तत्र किं गुरुकुले वासं स्मरसित कृत्वा एकं पद्यं दत्तं। तत्र मातृपित्रोः प्रथमं गुरुत्वं संस्कारदातुः द्वितीयं परन्तु यः मोक्षम् उपदिशति स अहमेव तु स तु अहमेव इति कृत्वा साक्षात् नारायणरूपता एव तस्य आचार्यं मां विजानीयात् नावमन्येत कश्चन अन्यत्रापि भागवते एव उक्तम्। जी जी स्वामिपादाः माता रूपं श्रुतेस्तवो भ्राता मरुद्गतो रूपं किं वर्तते पिता प्रजापतेः पिता रूपं प्रजापति दयाया भगिनी रूपं और पिता रूपं प्रजापतेः आचार्यं मां आचार्यं तु मां विजानीयात् नावमन्येत कञ्चन जी स्वामिपाद जी स्वामी। तो आचार्यः साक्षात् ईश्वर एव भवति। ईश्वरस्य अस्त्रिकालातीतः तस्य ईश्वरे जनिमृतिः भ्रमः येषां स्यात् तेषाम् एव एतत् समारोहः। नादपक्षे गुरवः शास्त्रं तैः यत् शास्त्रं चितं तस्मिन् व्याप्ताः नादात्मना अर्थरूपेण व्याप्ताः सन्ति। तर्हि ते तु शब्दादिवत् अनादिमत् एव अनादिनिधनः। यथा शब्द ब्रह्म अनादिनिधनः तथैव गुरुश्च शब्दाकृतिः गुरुः अपि अनादिनिधनः। अच्छा, तो वैयाकरणः अत्र प्रत्यवस्थितः आधारोऽधिकरणं विप्रसिद्धम्। इदं केषामाधार इत्यधिकरणशब्देन उच्यते। यत् श्रीकण्ठाचार्यः प्रतिपादयति इदमेकमधिकरणं तत्र अधिकरणं केषामाधार इत्यधिकरणशब्देन उच्यते इत्याकाङ्क्षायां तत्प्रवृत्तिनिमित्तोपन्यासेन अधिकरणापेक्षित अवयवान् दर्शयति। विषयो विषयश्चैव अत्र विषयः अस्माकं ये पारिभाषिके विषयो विषयश्चैव अच्छा अनुबन्धचतुष्टयं न न ये अधिकरणम् अनुबन्धचतुष्टयं मीमांसितं ह्यस्तने अस्माभिः अग्रेपि किञ्चित् अवशिष्टं। विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णयेति पंचांगम शास्त्रे अधिकरणं स्मृतम् इति अवसर संगतिः। हाँ जी सर। हाँ जी। तत्र प्रवृत्ति निमित्तोपन्यासेन अधिकरण अपेक्षित
तान् अवयवान् दर्शयति। अत्र एवं कश्चित् विभ्रमः जायते, ये गण्यतां भवतां ग्रन्थः प्राप्तं भवतां PDF इत्यस्मिन् वाट्सैप् मध्ये। विषय संशय पूर्वविषयः एकः, संशयः द्वितीयः, पूर्वपक्षसिद्धान्त एक एव, निर्णय संगति, तो एवं पंचविधः पंच अवयवः अधिकरणं सिद्ध्यति। अत्र निर्णय संगतीनां निर्णयः संगत्या एव सहाधिकरणस्य पंच अवयवान् वदन्ति। सिद्धान्त निर्णय इत्युक्तं, केचित् संगत्या सह, निर्णयः एव संगतिः। तत् उभय संग्रहार्थं वा निर्णीयते नितरां प्राप्यते इति व्युत्पत्त्या निर्णय शब्देन प्रयोजनं विवक्षितम्। अब निर्णय शब्देन प्रयोजनं विवक्षितं। संगतिः शास्त्र द्विकाध्याय पेटिका पूर्वाधिकरण पूर्व प्रतियोगी भेदात् षोडा भिद्यते। तो एवं अधिकरणः षड् अवयवः, अधिकरणस्य षड्विधा अवयवाः सिद्ध्यन्ते। पूर्वाधिकरण संगतिरापेक्षापवाद दृष्टान्त प्रत्युदाहरणादि भेदेन बहुधा विद्यते। एवं अधिकरणम् अपि शास्त्रेषु भिन्नभिन्नतया व्याख्यातम् अस्ति। सा तत्र तत्राधिकरणे स्फुटी भविष्यति। प्रथमम् इह सूत्रपदानि व्याख्यायन्ते, यद्यपि अथ शब्दस्य अनेकार्थस्य अपि आनन्तर्यार्थत्वं प्रसिद्धतरम्। आनन्त कृष्ण कार्ष्ण्य मंगल इत्यादि अनेकैषु अर्थेषु सत्सु अनेकेषु अर्थेषु आनन्तर्यम् एव तावत् प्रसिद्धतरम्। प्रसिद्धतर अर्थग्रहणे न व्याख्यानापेक्षा, न हि गोष्पदं किरणादि अर्थग्रहण इव शासनावद् अर्थग्रहणेऽपि व्याख्यानम् अपेक्षते। तथापि आनन्तर्य प्रतियोगी अलाभात् तदर्थत्वं न संभवति इति शङ्कामुद्भाव्य विवक्षित प्रतियोगी विशेष प्रदर्शनेन तन्निराकरणार्थम् आशंकावकाशप्रदानाय अथातो धर्म जिज्ञासा इत्यादि सूत्रे अथात इति निपात समुदायस्य आनन्तर्यार्थकत्वम्। अत्र निपात समुदायः अत इति निपातः भविष्यति। अथातो धर्म जिज्ञासा इत्यस्मिन् सूत्रे अतः इति निपातः वा? जी स्वामिपद। अथात इति निपात समुदायस्य अत इति निपातः भवति किम्? अथातः इति स्पष्टम्। अतः इत्यपि स्वामिपद निपाते अव्यय इति निपातः अव्ययः। निपाते आनन्तर्यार्थकत्वं भवदासादिभिरुक्तं पश्यतामत्रापि तथेति शङ्का स्यादिति तद्वारणाय च अथ शब्दं व्याचष्टे अत्र इति। प्रसिद्धतर अर्धग्रहणे संभवति अप्रसिद्धार्थग्रहणं न कार्यम् इति न्यायतः। सिद्धम अर्थांतरग्रहण योगम तत्र अनुपपत्ति उपन्यासेन दृढीकरोति, न तु इत्यादिना। अच्छा, भाष्ये वर्तते, भाष्यं पठ्यतां के.वी. कृष्णन् महाभागा। ननु अत्र अयं शब्दो अत्र अधशब्दोऽयमानन्तर्यार्थः न त्वथ योगानुशासनम् इत्यादौ इव अधिकारार्थः। अधिकारो हि आरम्भः न खलु ब्रह्मज्ञानेच्छा कर्तव्यत्वेन प्रारम्भयोग्या भवति। सा किल विषय रामणीयक मात्र संभाव्या। ओंकारश्च अथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कंठं भित्वा विनिर्यातो तस्मान् मांगलिका उभौ इति स्मृतेः अयम् अध शब्दो मंगलार्थो न वर्णनीयः। जिज्ञासायां मंगलार्थस्य अन्वयः संभवात्। अस्मदादीनां तु तत्र नास्ति बहुभेदः। मंगलाचरणं तु
वर्णमात्रेण कल्प्यते, शंखध्वनि इत्यादिवत्। ये अगार थकार इत्यादि प्रणवः ओंकारः इत्यादौ वर्णध्वनि मात्रेणैव मंगलाचरणं परिकल्प्यते इति पूर्वः पक्षः। तो अत्र जिज्ञासायां मंगलस्य अन्वयः संभवात्। मंगलार्थो न वर्णीयः। शास्त्रारंभः शिष्टाचार परिपालनार्थं मंगलाचरणं तु वर्णध्वनिमात्रेण कल्प्यते। मंगलादीनि मंगलमध्यानि मंगलान्तानि शास्त्राणि प्रचक्षन्ते। किं वाक्यं किमस्ति? न चयं पक्षान्तर परिग्रहार्थः। पूर्वमेकस्य अनुगततया तत्प्रसंगासंभवात्। अच्छा, न तो भोजन गमनादिवद् अनियतं यत् किंचित् पूर्ववृत्तम् अपेक्ष्य अयमथ शब्द प्रयोगः। नियत सामग्रीभूतस्य कस्यचित् अत्र विवक्षितत्वात् यस्य संपत्तिः इह क्रियाधिकारिविशेषणतया ब्रह्मविचारस्य साधनं तत्पूर्वभावीति विज्ञायते। अथ अष्टवर्षादित्युक्तो अथ अष्टवर्षत्वादियुक्त ब्राह्मणमुपनयित। अत्रस्य किञ्चित् शिवार्गमणिदीपिका अवलोक्यते। प्रसिद्धतरार्थग्रहणे संभवति अप्रसिद्धार्थग्रहणं न कार्यम् इति न्यायता। अत्र शंका भवति, यदि प्रसिद्धार्थग्रहणे प्रसिद्धतरः अर्थः भवति, तत्र प्रसिद्धार्थतरः प्रसिद्धार्थतमः अर्थे बहुविधेषु अर्थेषु अर्थद्वयोः तरप्तमप इति निर्णेतुम् अशक्यत्वात् किं कार्यम्? अधिकारार्थं तु न भवति इति। एक सेकंड जी संपदा। अधिकारार्थं तत्र तरप्तमप इति प्रसिद्धतार्थग्रहणे संभवति अप्रसिद्धार्थग्रहणं न कार्यम् इति न्यायतः सिद्धम् अर्थान्तरग्रहणायोगं तत्र उपपत्त्युपन्यासेन दृढीकरोति, न तु इत्यादिना। ननु जिज्ञासा शब्दस्य धर्मं ज्ञातुम् इच्छेत तदपि जिज्ञासस्व अनुवेष्टव्य सविजिज्ञासितव्य इत्यादि लौकिक वैदिक प्रयोग प्राचुर्यात् शक्त्या निरूढलक्षणया वा विचारपरत्वं संभवति इति तस्य अत्र विचारार्थस्य ग्रहणे विचारस्य प्रारंभ योग्यता अस्ति। शास्त्रे कस्य जिज्ञासा शब्दस्य तत्र पुरा यत् प्रोक्तं जिज्ञासायां मंगलार्थस्य अन्वयः संभवात्। जिज्ञासा शब्दे मंगलस्य अन्वयः न संभवति। तत्र शिवार्गमणिकार अत्र वादिना आशंक्यते तद् जिज्ञासा अन्वेष्टव्य इत्यादि लौकिक वैदिक प्रयोग प्राचुर्यात् शक्त्या निरूढलक्षणया च विचारपरत्वं संभवति। तस्य अत्र विचारार्थस्य ग्रहणे विचारस्य प्रारंभ योग्यता अस्ति। शास्त्रे चोत्तरस्य स्वरूप प्रमाण साधन फला अन्यतममुखेन प्रत्यधिकरणं विचारः क्रियत इति योगानुशासनं शास्त्रमधिकृत्यम् इत्यादि व्याख्यानवत् ब्रह्मविचारात्मकं शास्त्रम् अधिकृतं वेदितव्यम् इति व्याख्यायां नार्थबाधः। तत्र यत् अधिकारो हि प्रारम्भः न हि ब्रह्मज्ञानेच्छा कर्तव्यत्वेन प्रारम्भयोग्या भवति इति यत् श्रीकण्ठाचार्येण विमितं तत् प्रत्याक्षिप्तम्। योगानुशासनम् अथ योगानुशासनम् इत्यस्मिन् अथ शब्दस्य अधिकारार्थं यद् भवति व्याख्यानं तद्वत् ब्रह्मविचारात्मकं शास्त्रम् अधिकृत्य वेदितव्यम् इति व्याख्यायां का बाधः अर्थबाधः न समायाति।
न च वाच्यं प्रारभ्यत इति अनुक्त्वापि प्रारम्भाद् एव अवगन्तुं शक्यं प्रारभ्यमाणत्वं न शब्देन प्रतिपादनीयं न हि युज्यमानं वचनं ब्रवीमि इत्युक्ति मन्तरेण अपि उच्यत इति अवगन्तुं शक्यम्। न च वाच्यं प्रारभ्यत इति अनुक्त्वापि तत्र प्रारभ्यत अथ शब्द अथ ब्रह्म जिज्ञासा प्रारभ्यत इति न उक्तम्। अधिकारः प्रारम्भः भवति। अग्रे पठ्यते भवतः। ब्रवीमि शक्यं ब्रवीमि इति शब्देनापि प्रतिपादयन्ति इति प्रतिपादयन्त्येव त्वास्मि वच्मि विदुषां समवायोऽत्र तिष्ठति आत्मायां मतिमास्थाय स्थितिमत्र विधेहि तत् इत्यादयो हि श्लोकाः पठ्यन्ते। तथा च तादृशेषु श्लोकेषु वच्मीत्येवम् आदिवाक्यम् आनर्थक्य परिहारोपदेश रूपतया परिणम उच्यमानार्थस्य अवश्य कर्तव्यत्वम् अलङ्कारिको उक्तरीत्या अत्र प्रारंभ प्रतिपादनं प्रारंभोपयुक्तादिकार्यार्थि सद्भावाभिव्यनक्तीति तद अलाभ प्रयुक्त अनारंभणीति आरंभणीयत्व शंका निराकरणेनार्थवत् भवेदिति चेत् तदलाभ प्रयुक्त अनारंभणीयत्व शंका तत्र यदि प्रारंभार्थं नास्ति अधिकारः प्रारंभार्थं भवति। यदि अधिकारः नास्ति अथ योगानुशासनम् इत्यस्मिन् अथशब्दादिवत् अथशब्दश्चत्र प्रारंभार्थं भवति, नहीं अधिकारः प्रारंभार्थं भवति, तो तत्र नारम्भणीयम् इत्येव स्थितिः स्यात्। अनारम्भ तदलाभ प्रयुक्त अनारम्भणीयत्व शंका यत् जन्यते तस्याः शंकायाः निराकरणेन अर्थवत् भवेत् इति चेत् वादिना ये पूर्वपक्षः इति चेत् सत्यम्। अग्रे वक्ष्यति आनन्तर्याभिधानमुखेन विशिष्टाधिकार्यादिलाभे संभवति सामान्यतः साधिकारत्वादिमात्र द्योतनप्रयोजनमधिकारार्थत्वं नाङ्गीकर्तव्यम् इति भावः। आनन्तर्याभिधानमुखेन विशिष्य अधिकारी आदिलाभ अधिकारिणः लाभे ये अग्रे संपत्ति इत्यादि मीमांसायां अधिकारिणां लाभे संभवति सामान्यतः साधिकारत्वादि मात्र द्योतन प्रयोजनम् अधिकारार्थं नाङ्गीकर्तव्यम् इति भावः। तो एतावता किं न तु अथ योगानुशासनम् इत्यादौ इव अधिकारार्थः किम् अथ शब्दः अन्वयस्य असंभवादिति। द्वितीयः हेतुः जिज्ञासायां मंगलार्थस्य अन्वयः संभवात्। जिज्ञासायां प्रति मंगलस्य कर्तृकरणाधिकारकभावेन अन्वयः संभवात्। कर्तृकरणाधिकारकभावेन मंगलं भवति कर्तृकरणाधिकारकभावेन जिज्ञासायां मंगलस्य संभवः नास्ति। न्याय व्युत्पादनार्थं प्रवृत्ते सूत्रे ब्रह्मजिज्ञासा मंगलम् इति स्थावकत्वेन अपि अन्वयः संभवात् इति भावः। ब्रह्मजिज्ञासा मंगलम् इति अस्य जिज्ञासा न्याय इत्यादि उत्पादनार्थं शास्त्रारम्भः भवति। मंगलम् आचरितम् इति सूत्रकारेण स्थावकत्वेन स्थावक तत्र स्तुति इत्यादि रूपेण
तत्र अन्वयः न भवति। अथा तो ब्रह्म जिज्ञासा इत्यस्मिन् सूत्रे स्यादेतत्। अर्थात् ब्रह्म जिज्ञासा मंगलम स्थावकत्वेन अपि असंभवात् इति भावः पूर्वपक्षः। सूत्रकारेण शास्त्रारंभे मंगलमाचरितम् इति अवश्यं कल्पनीयम्। यद्यपि भगवान सूत्रकारो बादरायणः त्रैकालिकार्थतत्त्वदर्शित्वात् त्रैकालिक अर्थदर्शित्वात् प्रारीप्सिते शास्त्रे नास्ति समाप्ति परिपन्थी वर्तमानो भविष्यन् वा विघ्नः प्रचयगमनं चास्य स्वानुग्रहात् एव भविष्यति इति निश्चिन्वन् निर्विघ्न परिसमाप्ति प्रचयगमनार्थं मंगलम् अनपेक्ष्य शास्त्रारंभे प्रवृत्त इत्यपि कल्पयितुं शक्यम्। विवादिना अवश्यमेव मंगलम् इति स्थावकत्वेन अपि अन्वयः संभवात्। मंगलार्थस्य अन्वयः न संभवति इत्यस्य वाक्यस्य मीमांसा भवति। अत्र अस्य स्यादेतत् इति ब्रुवता ये स्यादेतत् वादिना अत्र प्रत्याक्षेप्यते। सूत्रकारः भगवान् बादरायणः कालदर्शी, तो मंगलाचरणस्य किं प्रयोजनं? प्रारीप्सितस्य ग्रन्थस्य निष्प्रत्युः परिसमाप्तिरेव मंगलाचरणस्य प्रयोजनं भवति। तैः त्रिकालदर्शिभिः बादरायणेन मुनिना सूत्रकारेण अत्र प्रारीप्सिते ग्रन्थे समाप्तिपर्यन्तं विघ्नाः न भविष्यन्ति इति कृत्वा मंगलं नाचरितम् इति। यपि मंगलम् अनपेक्ष्य शास्त्रारंभे प्रवृत्तिः यपि कर्तुं शक्यम्। मंगलाचरणं तु ध्वनिवत्, तथापि अनादि संप्रदाय सिद्ध अविगीत शिष्टाचार परिपालनार्थं मंगलं चकार इत्येव कल्पनीयम्। अतस्तदनुसारेण अथ शब्द मंगलार्थत्वम् अभ्युपगन्तुं युक्तम्। यद्यपि अथ शब्दस्य प्रोक्तं प्रसिद्धतरः अर्थः तर्हि एव भवति, यतोहि अप्रसिद्धतरः अर्थः न स्वीक्रियते। अप्रसिद्धम् अर्थं व्यावृत्य प्रसिद्धः अर्थः आदि। अत्र मन्ये शिवार्कमणि दीपिकाकारस्य मते प्रसिद्धस्तु आनन्तर्यम् एव। प्रसिद्धः अर्थः आनन्तर्यम्, अप्रसिद्धः अर्थः माङ्गल्यं। मंगलं च अतस्तदनुसारेण अथ शब्दस्य मंगलार्थत्वम् अभ्युपगन्तुं युक्तम्। जिज्ञासायां मंगलस्य अन्वयो न संभवति इति चेन् मा भूत्। अनेन यत् श्रीकण्ठाचार्येण प्रोक्तं जिज्ञासायां मंगलार्थस्य अन्वयः संभवात्। शास्त्रारंभे शिष्टाचार परिपालनार्थं मंगलाचरणं तु वर्णध्वनिमात्रेण कल्प्यते, न चायं पक्षान्तर परिग्रहार्थः। यः अपरः पक्षः यत् अधिकारः और किम् अपरः पक्षः किं कृष्ण कार्ष्ण्य मांगल्य आनन्तर्यं तु स्वीकृतम्। आनन्तरं स्वीकृतं सर्व जन्माद् अनन्तरमेव ब्रह्मजिज्ञासा भवति इति अन्तर्भावः भवति। तदन्वयस्य वेदादिशास्त्रात् तदन्वयस्य अविवक्षितत्वात् शास्त्रारम्भसमय कर्तव्यमङ्गलाचरणार्थस्य शब्दस्य ततः पार्थक्यस्य एव उचितत्वात् इत्याशङ्क्याः। तत्र तु यदि मंगलार्थम् अभिगृह्यते, मंगलार्थम् एव वा गृह्यते, किं भविष्यति? पक्षान्तरग्रहणम्। तत्र ये दोषः भविष्यति। तत्र जिज्ञासायाम् अन्वयस्य वीक्षते शास्त्रारम्भसमये कृते मंगलाचरणार्थस्य अधशब्दः पार्थक्यस्य उचितत्वात् इत्याशङ्क्य शास्त्रार्थम् अधशब्दो मंगलप्रयोजन न कल्पनीयं। मंगलं चकार इति तथापि अनादि नहीं,
अतस्तदनुसारेण अथ शब्दस्य मंगलार्थत्वम् अभ्युपगन्तुं युक्तं जिज्ञासायां मंगलस्य अन्वयो न संभवति चेत् मा भूत् वादिना पूर्वपक्षी एवं आक्षिपति तदवन् अन्वयस्य विवक्षितत्वात् शास्त्रारंभ समय कर्तव्य मंगलाचरण अर्थस्य अथ शब्दस्य ततः पार्थक्यस्य एव उचितत्वादित्याशंक्याः शास्त्रारंभ इति। ये जिज्ञासायां मंगलस्य अन्वया संभवात् इति मंगलार्थ अथ शब्दस्य मंगलार्थत्वं कथं निरस्तम् इति स्पष्टं जातं न वा? जातम्। इदानीं शास्त्रारम्भे शिष्टाचार परिपालनार्थं मंगलाचरणं तु वर्णध्वनिमात्रेण कल्प्यते। तत्र यथा अस्माकं मते शङ्खध्वनि इत्यादिवत् तत् श्रुत्या एव मङ्गलप्रयोजनकं भवति। तस्य मुख्ये अर्थे प्रसिद्धतरे अर्थे न स्वीकृतं माङ्गल्यं। शास्त्रारम्भ इति माङ्गलिका न तु मङ्गलाविधायक अथ शब्दो मङ्गलप्रयोजन इति ओङ्कारश्चेति श्लोकेन उच्यते। तस्मात् माङ्गलिका उभौ तत्र मंगलप्रयोजन इति ओंकार इति श्लोकेन उच्यते न तु मंगलाविधायक। मंगल इति पदे मांगल्यस्य अविधायकत्वं नास्ति। अत्र केवलं किमस्ति मंगलप्रयोजनं तथापि भवति। माङ्गलिकौ इत्यस्य तदस्य प्रयोजनम् इति पातञ्जल सूत्रं वर्तते। रामसलाई महाभाग मंगलानन्तरारम्भ प्रश्नकाष्ण मंगलिकाौ इत्यस्य तदस्य प्रयोजनम् इति। जी जी अर्थान्तरे शक्तेपि केवल स्मरण मात्रेण उच्चारण मात्रेण मांगलिकम् आनुषंगिकं विधानम् इति तात्पर्यं सर्वदा। हाँ, यदि अर्थान्तरे शक्तः तथापि यथा जलानयनम् अन्यत् प्रयोजनं तथापि तद्दर्शनं दृष्ट्वा यात्रायाः शुभं भवति एवं प्रकारेण अथ शब्दम् उच्चारित्वा माङ्गलिकः आनुषङ्गिकतया प्रवृत्तो भवति। माङ्गलिकौ इति उभयोः ओङ्कारस्य ओङ्कार शब्दात् शब्दः इति माङ्गलिकौ मंगलम मंगलप्रतिपाद्यौ इत्यर्थः। तत् अर्थः नास्ति मंगलम परंतु तद उच्चारणे स्वतः मंगलम भवति इति तात्पर्यम्। अत्र सूत्रविहित ठक् प्रत्ययान्तत्वात् हाँ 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 मंगलम आचरति इति माङ्गलिकौ। मंगलम आचरति हाँ हाँ इति माङ्गलिकौ। अच्छा मंगलम आचरति इति माङ्गलिकौ। हाँ हाँ अत्र मंगलाविधायकत्वं नास्ति। मंगलाविधायकत्वं नास्ति। अत्र मंगलप्रयोजन मंगलाविधायकत्व इति शास्त्रार्थः वर्तते। हाँ यथा स्वामी पदायते निपाता भवन्ति निपातानां द्योतकत्वम् अस्ति वाचकत्वम् अस्ति एव न। अच्छा अतः बहुवः अर्थाः एभिर्द्योत्यन्ते तथापि मंगलस्यापि आनुषङ्गिकतया प्रतीतिः भवति। निपातानां तु अविधायकत्वं न भवति। हाँ अविधायकत्वं भवत्येव न द्योतकत्वमेव भवति। सिद्धान्तः अस्ति कश्चित्। जी तत् मंगलाविधायकत्वस्यापि सत्त्वेपि नात्र मंगलाविधानेन समीहित सिद्धिः। हाँ हाँ जी जी किंतु मंगलानुष्ठानेन जी जी ये शिवार्कमणि दीपिकायां मंगल अनुष्ठानेन न खलु आरंभे मंगलाविधातव्यम् इति शिष्टानां समयः परंपरा परिपाटीव नियमः। जी जी किंतु मंगलम कर्तव्यम् इति। जी जी मंगलम अविधातव्यम् इति अत्र मंगलाविधायकत्वं निरस्यते। जी जी यतोहि आरंभे मंगलाविधातव्यम् इति नास्ति शिष्टाचारः। जी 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 किन्तु मंगलं कर्तव्यम् इत्येव जी जी परंपरातः प्राप्यते। जी अतः सूत्रकृत आनन्तर्याविधान मुखेन पक्षितार्थ सिद्धि औपायिकतया सा सूत्रेण ऐकवाक्यतापन्नमेव अथ शब्दम् उच्चारयन् तदुच्चारण रूपं तदाकरणन रूपं वा मंगलं कृतवान् इति कल्पयितुं युक्तम् इति भावः। जी जी तो अस्य कृते
मंगलार्थम इति अन्यत् कश्चित् अप्रसिद्धार्थः कल्पयितुं हाँ जी, इति न करणीयम् इति। न करणीयम्। अब आज स्वामिपादः जी एकं वाक्यमायाति महाभाष्ये, जी पश्यति तु आचार्यः, आचार्यः पश्यति आत्मनः योगवयमाध्यमेन योगवैलक्षण्येन स पश्यति कस्मिन् शब्दे मङ्गलमस्ति कुत्र नास्ति, यतः तत् प्रयुङ्क्ते, परन्तु मङ्गलार्थता नास्ति, तत् प्रयोगमात्रेण मङ्गलस्य पश्यति। पश्यत्वा आचार्याः योगिनः एव जानन्ति कस्मिन् अस्ति कस्मिन् नास्ति न सन्ति अस्ति, अतः पश्यत्वा आचार्यः पश्यति अद्यस्ति मङ्गलम्। आचार्य तदेव हाँ हाँ, दीपिकाकारेण अपि लिखितं। अच्छा तत्र अच्छा, शिष्टानां समयः नास्ति, समयः नास्ति। आचार्यपरम्परातः जी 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 आचार्यपरम्परातः जी एवं जी न प्राप्तम्। जी स्वामिपाद। सूत्रकृता विवक्ष अच्छा अथैवं मन्यस इत्यादौ पक्षान्तरपरिग्रहोऽपि अथ शब्दस्य अर्थो दृष्टः सोऽत्र न संभवति। पूर्वं कस्यचित् पक्षस्य अनुपन्यस्तत्वात् इत्याह न च। एवं अथ शब्दस्य आनन्तर्यार्थे स्थिते तस्य स्वाभिमतं पूर्ववृत्तं प्रतियोगी निर्दिधारयिषुः पक्षान्तरं प्रतिक्षिपति न चेति। न च भोजनगमनवद् अनियतं यत्किञ्चित् पूर्ववृत्तम् अपेक्ष्य अयमथ शब्दप्रयोगः। एवं अथ शब्दस्य आनन्तर्यार्थे स्थिते तस्य स्वाभिमतं पूर्ववृत्तं प्रतियोगी निर्दिधारयिषुः पक्षान्तरं प्रत्यक्षपति न चेति यस्य सम्पत्तिरधिकारी विशेषणतया ब्रह्मविचारस्य उपयोगिनी भवितुमर्हति। तदेव विचारे नियतसामग्रीभूतं किञ्चिदत्र पूर्ववृत्तं सूत्रकृता विवक्षितम् इति वक्तव्यम्। अत्र आनन्तर्यं सम्पत्ति अधिकारी विशेषणतया ब्रह्मविचारस्य उपयोगिनी यस्य सम्पत्ति अधिकारी विशेषणतया यस्य सम्पत्तिर्भवति तदेव विचारे नियतसामग्रीभूतं किञ्चिदत्र पूर्ववृत्तं सूत्रकृता विवक्षितम् इति वक्तव्यं, न तु भोजनादि अनियतं किञ्चित्। निष्प्रयोजनस्य तस्य प्रतिपादने सूत्रकारस्य अनवधेयवचनत्वप्रसङ्गात् इति भावः। ये भोजनादिवत् यद् अनियतं किमपि अत्र यदि विवक्षितं स्यात् तत्र अनवधेयवचनत्वं सूत्रकार्ये स्यात् तन्न सम्भवति। सूत्रकारः तु अत्र साक्षात् किं सर्वज्ञ एव प्रोक्तम्, अनेनपि स्वीकृतं सर्वज्ञशिखामणिना। सर्वज्ञशिखामणि भगवान् व्यासः इति श्रीकण्ठाचार्यः सूत्रकारं विशिंशति। तो तत्र अनवधानादि प्रसंगः नाशङ्कनीयम्। अनवधेयवचनत्वप्रसंगः अध्ययनं तर्हि पूर्ववृत्तम् इति अस्तित्वम् अस्ति, अध्ययनं तर्हि पूर्ववृत्तम् अस्ति इति आशङ्कते अथ इति। तस्य पूर्ववृत्तं किमस्ति यस्य अनन्तरं ब्रह्मजिज्ञासा स्यात् तत् अध्ययनम्। अस्माकं मतेऽपि स्वाध्यायानन्तर्यं तु सामान्यम्। अध्यापनविधिः अध्ययनस्य अनुष्ठापकः, न स्वविधिः निर्नियोज्यत्वादिति प्राभाकराः वदन्ति। अथ प्रभाकरः मीमांसकः। प्रभाकरः मीमांसकाः अध्ययनं तर्हि पूर्ववृत्तम् अस्तु इत्याशङ्कते। अथ अध्यापनविधिः अध्ययनस्य अनुष्ठापकः,
न स्वविधि स्वाध्यायो ध्येतव्यः वर्तते। स्वाध्यायो ध्येतव्यः अध्ययनं विधानम् अध्यापन विधि। तैत्तिरीये तु उभयोः वर्तते। ये प्रवचन स्वाध्याय प्रवचना ज्ञान न प्रमथितव्यम्। तत्र स्वाध्याय प्रवचनम् अध्यापनं भवति। स्वाध्यायः अध्यापन विधिः अध्ययनस्य अनुष्ठापकः न स्वविधिः निर्नियोज्यत्वात् इति प्राभाकराणां मते। तथा अभ्युपगमे अध्यापन विधिना लब्धानुष्ठानस्य अध्ययनस्य अधिकार्यपेक्षा भावात्। स्पष्टं भवति न वा? प्राभाकराणां मते अध्यापन विधिः अध्ययनस्य अनुष्ठापकः विधिः नास्ति। अध्येयो ज्ञेयश्च ब्राह्मणेन निष्कारणो निष्कारणः षडङ्गः धर्मः अध्येयो ज्ञेयश्च ब्राह्मणेन निष्कारणः किं भवति? षडङ्गो वेदो ध्येयो ज्ञेयश्च। तत्र अध्ययन विधिरेव वर्तते। अध्यापन स्वविधि अध्यापन विधि स्वविधिः नास्ति। अध्ययनम् एव तावत् पूर्ववृत्तत्वम्। अध्यापन विधेः अध्ययनस्य अनुष्ठापकं स्वविधिः नास्ति निर्नियोज्यत्वात् अध्यापकत्वे कश्चित् नियोजयितुं न शक्यते इति प्राभाकरः। तथा अभ्युपगमे अध्यापन विधिना लब्धानुष्ठानस्य अध्ययनस्य अधिकारी अपेक्षा भावात् अर्थज्ञानकामो अधिकारी न कल्पनीय इति अर्थज्ञानकामो अधिकारी न कल्पनीयः इति अर्थज्ञानस्य अध्ययनविध्यङ्गीकृतफलत्वाभावेन विचारस्य अध्ययनं प्रति फलोपकारी अंगत्वाभावात्। यः अर्थज्ञानकामः केवलं ये वचनं अक्षरग्रहणमात्रम् अभूत्, अर्थज्ञानं यस्य नास्ति सा अधिकारी अत्र नास्ति। इत्यनेन अर्थज्ञानस्य अध्ययनविधि अंगीकृतफलत्वाभावेन विचारस्य अध्ययनं प्रति फलोपकारी अंगत्वाभावात्। अर्थज्ञानस्य अध्ययनविधि अंगीकृतफलत्वाभावेन अर्थज्ञानस्य अध्ययनविधि अंगीकृतफलं न भवति। अतएव विचारस्य अध्ययनं प्रति फलोपकारी अंगत्वं न भविष्यति। कथं? यदि अर्थज्ञानकामः अधिकारी कल्प्यते। विचारे वेदाध्ययनस्य नियतसामग्रीत्वेन पूर्ववृत्तत्वं न सिद्ध्येदिति इति मत्वा अध्ययनं स्वविधि प्रयुक्तम् इति निर्दिष्टुं निर्दर्शयितुम् इति दर्शयितुं विशिनष्टि अष्टवर्षत्वाद् इत्यादिना विशेषणचतुष्टयेन। विशेषणचतुष्टयम् अष्टवर्ष, गर्भाद् अष्टवर्ष इत्यादि ब्राह्मणम्। गर्भात् पूर्व भाष्यं शिखण्ड भाष्यं पठ्यताम्। गर्भात् वर्षादि उपयुक्त उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्य इति स्वविधि प्रयुक्ततया नित्य प्राप्तस्य नियमोपासिताचार्य मुख लब्धाक्षर ग्रहण रूपस्यार्थ ज्ञान फलस्य वेदाध्ययनस्य ब्रह्म विचारात् पूर्वभावित्वं युक्तम्। अत्र पूर्वभावित्वं कस्य भवति? पूर्वभावित्वं युक्तम् आदि युक्त ब्राह्मणादि उपयुक्त आदि इत्यनेन क्षत्रियाणामपि ग्रहणं वर्तते। अष्टवर्षं ब्राह्मणो उपनयेत, 12 वर्षं क्षत्रिय। गर्भाष्टमे ब्राह्मणान् उपनीयेत इति वाक्यार्थं उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्य इति स्वविधि प्रयुक्ततया नित्य प्राप्तस्य नियमोपासित आचार्य मुख
नियमोपासित तत्र आचार्य गुरुकुलवासादि नियमोपेतम् आचार्यस्य उपासनां विधाय तदनन्तरं तस्य मुखात् लब्धाक्षरग्रहणरूप आचार्यस्य मुखात् यत् तत्र अक्षरग्रहणरूपस्य अर्धज्ञानफलस्य आचार्यस्य मुखात् उच्चारण प्रत्युच्चारणरीत्या अक्षरग्रहणं भवति। तस्यैव साङ्गवेद्या तत्र अत इति पदेन कृत्स्नवेदं कृत्स्नम् अधीत्य वेदम् अधीत्य वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं युक्तम्। वेदाध्ययनम् अस्य पूर्वभावित्वम् एतावता ब्रह्मविचारसाधनं तत्पूर्वभावी इति विज्ञायते। तो अत्र अर्थशब्दस्य कार्ष्णम् इति शब्दस्य अपि कार्ष्ण्यं कृत्स्नं कार्ष्ण्यं मङ्गलम् आन्तर्यम् अधिकारः इति कृत्स्नकार्ष्ण्येषु अथो अथः एक संग्रहश्लोकः वर्तते अर्थशब्दस्य सर्वेषाम् अर्थान्तराणां। किन्तु अत्र अस्य मते शिवार्कमणिदीपिकाकार मते प्रसिद्धतरः अर्थः स्वीक्रियते। अप्रसिद्धतरम् अर्थं व्यावृत्य स्वीक्रियते। तो मङ्गलार्थम् अप्रसिद्धं मङ्गलार्थं यद् भवति तत् किं न करणीयं तत्र भवति शिष्टाचारपालनार्थं मङ्गलाचरणं तु वर्णध्वनिमात्रेणैव कल्प्यते। अत्र परिग्रहार्थः नास्ति। पक्षान्तरे प्रसिद्ध अन्येषु एकस्य अर्थशब्दः अन्येपि अर्थे ग्रहीतुं शक्यः इति पक्षान्तरः। न स्वविधेः निर्नियोज्यत्वात् इति प्रावश्च अष्टवर्षत्वात् इत्याना विशेषणचतुष्टयेन एवं अध्यापनविधिप्रयुक्तत्वम् अध्ययनस्य कल्पयन्ति। वेदाध्ययनस्य नियतसामग्रीत्वेन वेदाध्ययन नियतसामग्री ब्रह्मविचारे वेदाध्ययनस्य अनन्तरं ब्रह्मविचारे प्रवृत्तः स्यात्। अध्ययनविधिर्न स्वविषयानुष्ठापकः निर्नियोज्यत्वात् न च विश्वजिन्यायेन नियोज्यः कल्पनीयः। विश्वजिता यजेत इति इदानीं ममापि भवता स्मर्यते रामसलाई महा विश्वजित न्यायेन नियोज्यः कल्पनीयः। अष्ट अध्ययन विधिः न स्वविषयानुष्ठापकः अर्थात अध्यापन विधि अध्ययनस्य अनुष्ठापकः न स्वविधि स्वयं अधीतः स्वतः अधीयत इति अत्र स्वविषयानुष्ठापकत्व तत्र नास्ति। निर्नियोज्यत्वात् अध्ययन विधि इत्यस्य न च विश्वजित न्यायेन नियोज्यः कल्पनीयः। विश्वजिता यजेत इति अत्र कश्चित् न्यायेन नियोज्यः कश्चित् अत्र न कल्प्यते। कस्मिन् अध्ययनविधौ स्वर्गकामादि नियोज्यैर्दर्शपूर्णामासादिभिः प्रयाजादीनाम् इव आचार्यक कामनियोज्येन अध्यापन विधिना अध्ययनस्य प्रयुक्तिः। तत्र गुरुकुलवासादि नियमेपि यदानीम् आचार्यः आकारयति अध्यापयति तदानीमेव अध्ययनं भवति। कल्पना अनपेक्षणात् तथा हि उपनयनपूर्वकात् अध्यापनात् आचार्यकं निष्पद्यते। उपनीयतु यः शिष्यः वेदमध्यापयेत् इत्यादि स्मृतिवचनात्। तदनुसारेण अष्टवर्षादिश्रुतौ आत्मनेपदबलात् उपनयने उपनीयतु यः शिष्यः अर्थात आचार्येण उपनीयते। आचार्यः तत्र छान्दोग्यादौ अपि होपनिन्युः उपत्वानेष्ये तत् उपनयनम् आचार्येणैव करणीयम्। उपनीयतु यः शिष्यम् इत्यादि स्मरणात् तदनुसारेण अष्टवर्षादिश्रुतौ आत्मनेपदबलाद् उपनयने
प्रतीयमानस्य आचार्यकस्य आचार्यकहेतुत्वस्य तन्निर्वर्त्याध्यापनद्वारकत्व कल्पनौचित्यात्। तत् निर्वर्त्य द्वारकत्व कल्पना औचित्यात्। तृतीयमानस्य उपनयने य आचार्यः तेन तस्यैव ये स्वाध्यायाध्ययनविधिर्भवति अध्यापनविधिः अध्ययनस्य अनुष्ठापकः न तु स्वविधिः। तदनुसारेण अष्टवर्षादि तद् वेदो नित्यमधीयताम् इत्यादि वाक्येषु अपि स्वयं न अधीयताम्। वेदो नित्यमधीयतां तदुदितं कर्मसु अनुष्ठीयताम् इति अस्मिन् उपदेशपञ्चके अस्माकम् आचार्यैः अपि एवं प्रोक्तं। तस्य अत्र विस्तीर्णा मीमांसा जाता। स्वयं न अधीयेत किन्तु अध्यापनविधिः अध्ययनस्य अनुष्ठापकः। उपनीयतु यः शिष्यं वेदः अध्यापयेत् इति आचार्यलक्षणं स्मृत्यादिषु यत् तदनुसारेण अष्टवर्षादि श्रुतौ आत्मनेपदबलात् उपनयने प्रतीयमानस्य आचार्यकहेतुत्वस्य तन्निर्वर्त्य अध्यापनद्वारकत्व कल्पना औचित्यात्। स्पष्टम्? तदाचार्यकं यद्यपि आधान निष्पाद्यम् नीयत्वादिकम् इव अलौकिकातिशयरूपं न स्वतः पुरुषार्थः। ये किं भवति अग्निम् आदधीत वसन्ते ब्राह्मणः अग्नीन् आदधीत्वा तदाचार्यकं यद्यपि आधान निष्पाद्य आहवनीयत्वादिकम् अलौकिकातिशयरूपं न स्वतः पुरुषार्थः तथापि आचार्याय दक्षिणा देया इति स्मरणात् दक्षिणादानादिहेतुत्वेन गौणपुरुषार्थो भवति इति अतस्तत्कामो अध्यापनविधौ नियोज्य इति सनियोज्यकत्वेन तेन विधिना अध्यापनं तावत् प्रयुज्यते। तद् यद्यपि लौकिकेन अपि अध्ययनेन निर्वहति, लौकिकम् अध्ययनं तेनापि एवंविध निर्वाहः भवति ये साधारणेषु स्कूल इत्यादौ, तथापि उपनयनद्वारा विहितस्य एव अध्ययनस्य तेन प्रयुक्तिः। लौकिकेन अध्ययनेन अपि एवं सिद्ध्यति। तद्वत् यत् लौकिकम् अध्ययनं इदानीं संस्थानादौ यद् वेदाध्यापनं वेदार्थाध्यापनं भवति तेनापि एवमेव सिद्ध्यति। दक्षिणा इति स्थाने वेतनं प्राप्यते। तद् यद्यपि लौकिकेन अपि अध्ययनेन निर्वहति तथापि उपनयनद्वारा विहितस्य एव अध्ययनस्य तेन प्रयुक्तिः। कथम्? उपनयनं तावत् अध्यापनाङ्गम्। उपनीयतु यः शिष्यम् इति स्मृतौ उपनयनाध्यापनयोः समानकर्तृकत्वप्रतिपादनात्। तत्र मुख्यम् उपनयनस्य मुख्यम् अध्ययनम् एव तावत् मुख्यं प्रयोजनं भवति। अष्टवर्षं ब्राह्मणम् उपनयीत समध्यापयीत अध्यापयीत इति श्रुतौ तत् शब्दपरामृष्ट उपनीत स्वाध्याय उपनीत स्वाध्यापनान्वया अवगमात् उपनीतस्य अध्यापन अन्वया अवगमात्। उपनयने वेदारम्भ असमावर्तनं वेदारम्भ प्रवृत्ति समावर्तनपर्यन्तं उपनयनम् इति संज्ञा भवति। उपनीता इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलत्वप्रतिपादनात् च उपनीय अर्थात उपनीय एव तस्य पूर्वं यदि माणवकम् अध्यापयेत् चेत् तस्य क्वचित् एवं लिखितं रामसलाई महाभारत।
माणवकः उपनयनात् पूर्वं यदि वेदाध्ययनं कुर्यात् तस्य आयुः ह्रस्यति, ओहो, अल्पायुः भवति। जी जी स्वामिपाद। उपनयनानन्तरमेव कर्तव्यम्। अर्हता एव नास्ति स्वामिपाद। भगवन् अर्हता एव नास्ति तथा प्राक्। ततः प्राग् यदि कश्चित् वेदारम्भादि पूर्वम् एव कश्चित् अध्यापयेत् चेत् तस्य माणवकस्य उपनीयमानस्य उपनेयः माणवकः अल्पायुर्भवति, अत एव तस्य पूर्वं न अध्यापनीयम्। जी स्वामिपाद। उपनयनस्य च उपनेयासक्तिः उपनयीत इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलप्रतिपादनत्वात् च। आत्मनेपदश्रुत्याः उपनीय इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलत्वात् प्रतिपादनात्। उपनीय आचार्यविषयकम् एव आत्मनेपदः। जी जी। उपनयनस्य उपनेयासक्तिः। जी जी। उपनेयासक्तिः प्रयोजनं दृश्यत इति तद्वारेणैव तदङ्गत्वम्। दृष्टद्वार उपनयीत इति आचार्यविषयकम्, उपनयनस्य तु उपनेयस्य दृशा तदङ्गत्वं, तद्वारेणैव तदङ्गत्वं। दृष्टद्वारे संभवति अदृष्टद्वारकल्पना योगात्। यद् दृष्टद्वारेण यत् संभवति तस्य अदृष्टद्वारेण कल्पना न स्यात्, न भवति। न च अध्यापनं प्रति अनुपयोगिनम्। उपनेयस्य आसक्तिः अध्यापनोपकारिणी इति उपनेयस्य अध्यापनापेक्षित व्यापारकाङ्गायाम् उपनयनं प्रक्रम्य विधीयमानम् अध्ययनं तद्व्यापारतया कल्प्यत इति उपनयनद्वारा विहिताध्ययनस्य अध्यापनविधिना प्रयुक्ति इति। तो एतावता पुरा प्रतिज्ञातं तस्य उपनयनद किमासीत् पुरा विहितस्यैव अध्ययनस्य तेन प्रयुक्ति। तथापि उपनयनद्वारा यदि स्वयमपि अध्येतुं शक्यते, लौकिकेन अपि अध्ययनेन तद् निर्वहति, लौकिक वेदव्यतिरिक्ते अध्ययने। तत्र तत् केवलं विहितस्य तत् अध्ययनं विहितं न भविष्यति। तत् अध्ययनं लौकिकरीत्या यत् अध्ययनं भवति तत् विहितं न भविष्यति। उपनयनम् ब्राह्मणादि अर्थम्। उपनयनम् उपनेय, अतः इदानीम् उपनयनं जातम्, उपनेतुः आचार्यस्य लक्षणानि प्रोक्तानि। कश्च तत्र उपनेयस्य आसक्ति अध्यापनोपकारिणी यदि उपनीतः। अच्छा, एतद् विघटनाय उपनयनमध्ययनस्य अङ्गं नाध्यापनस्य इति दर्शयितुम् आद्यविशेषणम्। अध्यापनस्य आचार्यः यः अध्यापयति स तु नूनम् उपनीतः भविष्यति, अधीत्य एव अध्यापयति। अत एव उपनयनम् अध्ययनस्य अङ्गम्, अध्यापनस्य न। अध्यापनस्य पुरा प्रोक्तम् अध्ययने निष्ठापकत्वम् एव तावत् इति दर्शयितुम् आद्यविशेषणम् उपनयनम् उपनेय ब्राह्मणाद्यर्थम्। तत्र उपनयनम् उपनेयः, यः उपनेयः यस्य उपनयनं युक्तं ब्राह्मणाद्यर्थः। वसन्ते ब्राह्मणोपनयीत, ग्रीष्मे राजन्यं, शरदि वैश्यम् इति द्वितीया श्रुतिभिस्तथावगमात्। ब्राह्मणादि आदि इति पदेन ब्राह्मणादीनां ग्रहणं भवति। क्षत्रियवैश्यानां वैश्ययोः अपि उपनयनं हितं। तादर्थं च तस्य तदीयकार्याध्ययनाङ्गत्वेन तदुपयुक्तत्वे निर्वहति, न तु अन्यदीयकार्य अध्यापनाङ्गत्वेन अन्योपयुक्तत्व इति। तो ये यत् पूर्वम् उपनेय ब्राह्मणादि अर्थं, तो अर्थं किं?
तस्य तदीय कार्य अध्ययनाद्यंगत्वेन तदुपयुक्तत्वे निर्वहति। ब्राह्मणः अध्यापनं ब्राह्मणस्य एव कार्यं भवति, तदर्थं तेन अध्येतव्यम्। तु अन्यदीय कार्याध्यापनाङ्गत्वेन अन्योपयुक्तत्वम्। तत्र युक्तिम् अर्थात् तत्र ब्राह्मणाद्यर्थं तत्र ब्राह्मणस्य अध्यापनाङ्गत्वेन और अन्येषाम् अध्ययनाङ्गत्वेन उपनयनं भवति। तत्र युक्तिं सूचयितुं ब्राह्मणाद्युपयुक्ते इति उपनयन विशेषणम्। यद्यपि यागेन स्वर्गं भावयेत् इत्यादिना द्वितीया श्रुति अवगतं निर्वर्त्य कर्मत्वं कार्यान्तराङ्गत्वं विनापि संभवति, तथापि संस्काररूपक्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेन एव निर्वाह्यम्। भूतभाव्युपयोगं हि द्रव्यं संस्कारम् अर्हति इति न्यायात्। ततश्च उपनयनसंस्कृतस्य भूतोपयोगाभावात् भाव्युपयोगे वक्तव्ये तस्य अध्यापनाङ्गत्ववादिनामपि अध्ययनं कुर्वन् माणकः तद्वारा तस्याङ्गं भवति इति वक्तव्यत्वात् उपनयने पूर्ववृत्ते सति प्रथमो उपनिपतितम् उपनेयगतत्वेन अन्तरङ्गं चाध्ययनं प्रति एवङ्गत्वं युक्तं न तु अध्यापनं प्रति इति शङ्कान्तरनिराकरणं तत्पूर्वकं युक्त्यन्तरं च सूचयितुम् उपनयन अङ्गकस्य इति अनुक्त्वा उपनयनसंस्कारपूर्वकस्य इत्युक्तम्। अनेन उपनयनाध्ययनयोर् आम्नाय पौर्वापर्यम् अत्र विवक्षितम्। उपनयन अध्ययनयोर् आम्नान पौर्वापर्यम्। उपनयनात् पूर्वम् अध्ययनं नास्ति, तस्य अनन्तरम् एव तावत् अध्ययनं भवति। तद्भविष्यति किम् अविहितस्य एव अध्ययनं। स्वाध्यायो ध्येतव्यः इति उत्तरवाक्यान् अन्वयिनो अध्ययनविधिग्रहणस्य काकाक्षिन्यायेन पूर्ववाक्ये अपि अन्वयात्। स्वाध्यायो ध्येतव्यः इति अत्र स्वाध्यायो ध्येतव्यः इत्यत्र गुरुकुले समावर्तितानां गृहस्थितानां यः स्वाध्याय सुवेदशाखादिपरः तद् अध्येतव्यः इत्येव अर्थः साधारणतया स्वीक्रियते। उत्तरवाक्य अन्वयिनो अध्ययनविधिग्रहणस्य काकाक्षिन्यायेन स्वाध्यायो ध्येतव्यः इति उपनीतमाणकविषयेपि काकाक्षिन्यायेन अस्य पूर्ववाक्ये अन्वयः भवति। ततः च उपनयनस्य उपनेय अर्थत्वे प्रतीते किमर्थम् इह उपनयनसंस्कारेण आचार्यसमीपं प्रापिता इति कार्याकाङ्क्षयो उपनयनविध्यन्तरम् अकर्तृकतया तस्य अध्ययनस्य कर्तृकाङ्क्षया चोपनयनाध्ययनयोर् ऐक्यवाक्यता संभवति। उपनयन अध्ययनयोर् एकवाक्यता संभवति। वाक्यप्रमाणेनापि तस्याध्ययनाङ्गत्वम् इति तेन सूच्यते। भवता ये माणवका उपनीताः रामसलाई महाभागा तेषां वेदारम्भः जातः न वा? अद्य भवता केचन ग्रामाभिजनानां बालकाः उपनीताः, तेषां किं व्रतबन्धमात्रम् अभूत् यद्वा वेदारम्भः जातः? रामसलाई जी सन्ति किम्? सन्ति तत् रामसलाई विहितस्य अध्ययनस्य कर्त्राकाङ्क्षया उपनयन अध्ययनयोरेकवाक्यता संभवति। वाक्यप्रमाणेनापि तस्य अध्ययनाङ्गत्वम् इति तेन सूच्यते। तत्र स्वाध्यायो ध्येतव्यः इत्यस्य मीमांसा। ननु च उपनीयते इति आत्मनेपदश्रुतिर्वाक्यप्रमाणात् बलवती चेत् न उपनयीत। आत्मनेपदश्रुतिः वाक्यप्रमाणात् बलवती इति चेत् न
उपनयीत इति आचार्यविषयकम् एव आत्मनेपदश्रुतिः तस्या वाक्येन विरोधाभावात्। तथा हि आचार्यकहेतुत्व विषय वैशिष्ट्यं समीपप्रापणरूपे धात्वर्थेन प्रत्यायते न तु आहत्य धात्वर्थस्य अध्यापनाङ्गत्वं बोध्यते। उपनयीत इति आत्मनेपदश्रुतिः वर्तते आचार्यः उपनयीत तत्र उपनयनं भवति पितुः माणवकस्य आचार्यसमीपे उपनयनं भवति। उपनयनस्य नैरुक्तिको अर्थः समीपप्रापणरूपेण धात्वर्थी आचार्यक हेतुत्ववैशिष्ट्यं तत्त्वाचार्यः न भविष्यति। उपनीय प्रापणम् उपनीय अर्थस्य समीपप्रापणम् उपनीय समीपप्रापणरूपे धात्वर्थेन प्रत्याय्यते तो आहत्य धात्वर्थस्य अध्यापनाङ्गत्वं बोध्यते। ये किं सम्माननोत्संजनाचार्य करणज्ञानभूति द्विति विगणन व्ययेषु नियः इति पाणिनिसूत्रं वर्तते। समानसंजनाचार्यकरणज्ञान भूति भृति विगणनाव्ययेषु नियः इति आचारकरणविशिष्टे धात्वर्थे आत्मने पदविधानात् नय धातुः नीय प्रापणार्थक धातुः वर्तते। नीय प्रापणे तत् नीय प्रापणे इति समीप प्रापण रूप धात्वर्थे समीप प्रापणं नयनं नी धातु वर्तते न नीय धातु उपनीयतु यः शिष्यं तत्तु आचार्यकहेतुत्वं साक्षात् उपनयनस्य न संभवति। उपनीयतु यः शिष्यं वेदमध्यापयेद्विजः सकत्वं सहरस्यं च तमाचार्यं प्रचक्षते। यः केवलम् अध्यायमात्रम् अध्यापयति सत्यम् उपाध्याय इति नामधेयः। भवतां तत्र उपाध्यायाः भवन्ति किम्? ये केवलं अध्यायमात्रं पठन्ति। उपाध्यायः तत्र आचार्यः भवति यः शिष्यम् उपनीय अत्र सर्वत्र पिता एव ब्रह्मोपदेशं कृत्वा प्रेषयति आचार्यं गुरुकुले सकल्पं सरहस्यं कल्पं रहस्यम् अर्थात वेदांगपूर्वकं रहस्यं मन्ये उपनिषद् भागः भविष्यति तमाचार्यं प्रचक्षते इति तस्य उपनयनपूर्वकाध्यापन कल्पक फलगत्वस्मरणात् किम् अध्यापन निर्वर्तन द्वारा इत्यनया प्रणालिकया निर्वर्तन समावर्तनम् इति प्रणालिकया तया ध्यावनाङ्गत्वं प्रत्याय्यत इति उपवादनीयम्। एवं च द्वारविचारे तस्याध्ययनाङ्गत्वम् एव सिद्ध्यति। तस्य अध्ययनाङ्गत्वम् एव सिद्ध्यति। कथम्? अध्यापन निर्वर्तन द्वारा इति प्राणिकाया अध्यापनाङ्गत्वं प्रत्याय्यत। अस्य अध्यापनस्य अध्ययनाङ्गत्वम् एव सिद्ध्यति। कथम्? उपनयनस्य अध्यापन निर्वर्तकत्वम् अपि न साक्षात्। उपनयनस्य अध्यापन निर्वर्तकत्वं साक्षात् न भवति, किन्तु उपनयनेन विना च नोपनेयस्य आचार्य समीप प्राप्तिः। तत्र उपनीतेन उपनय्यामि इति प्रोक्तम्। तां विना नाध्ययनम् अध्ययनं तां विना न अध्ययनं अध्ययनं विना नाध्यापनम् इति तदपि परम्परयोः
ताम बिना आचार्य समीप प्राप्तिम बिना, आचार्य समीप प्राप्तिम बिना अध्ययनं न भवति, अध्ययनं बिना अध्यापनं न भवति, तदपि परंपरया उपपादनीयम्। अध्ययनस्य परंपरया अध्ययनं, तदनन्तरम् अध्यापनं, तदनन्तरम् अध्ययनस्य पूर्ववृत्तम् आचार्य समीप गमनं, तो एवं परंपरया उपपादनीयम्। एवं च अस्यां परंपरायाम् अध्ययनस्य प्रथमनिविष्टत्वात् उपनेयगतत्वेन अंतरंगत्वात् उपनेयसंस्कारत्व प्रतिपादक द्वितीया श्रुति अनुग्रहात् उपनयनं विद्यार्थस्य श्रुतितः संस्कारः। एक आपस्तंभ धर्म है। आपस्तंभे विद्यार्थस्य यह विद्यामर्थयति तस्य श्रुतितः स्ववेद शाखा इत्यादि। अत्र तु आपस्तंभ धर्म सूत्रे उपनयनं विद्यार्थस्य उपनेय संस्कारत्व प्रतिपादक द्वितीय श्रुत्यनुग्रहात् प्रथमनिविष्टत्वात् अध्ययनस्य प्रथमनिविष्टत्वात् उपनेयगतत्वेन अंतरंगत्वात् उपनेय संस्कारत्व प्रतिपादक श्रुति द्वितीया श्रुति अनुग्रहात् श्रुतिः द्वितीया श्रुतिः किं भवति? अष्टौ ब्राह्मणम् उपनयित श्रुतिः स्मृतिश्चात्र उपनयनं विद्यार्थस्य श्रुतितः संस्कारः इति आपस्तंभ स्मृतिः। अध्ययनांगत्वेपि तस्य अग्न्यंगत्वेपि आधानस्य कृतफलोपकारत्ववत् यथा अग्न्याधानस्य अग्न्यंगत्वेपि आदधीत आदधाति इत्यादिवत् क्रतुफलोपकारत्ववत् अध्ययनफल फलोपकारकत्वस्य उपपत्त्या आत्मनेपदश्रुतेः तद अवलम्बनत्वोपपत्तेः। आत्मनेपदश्रुति यद्वर्तते ब्राह्मणम् उपनयीत किंच आत्मनेपदश्रुत्यैव अध्ययनांगत्वम् उपनयनस्य सिद्ध्यति। आत्मनेपदश्रुत्या एव अध्ययनांगत्वम् उपनयनस्य सिद्ध्यति। सम्माननादिति सूत्रेण आत्मनेपद विधानस्य अकर्तृ अभिप्रायार्थत्वात् अकर्तृत्व अभिप्राये अपि आत्मनेपदं भवति। क्रियाफलस्य कर्तृगामितया नयतेरात्मनेपदस्य स्वरितञ्यत् इत्यादि स्वरितञ्यतः इत्यादि सूत्रेण सिद्धत्वात्। ननु उपनयन प्रत्यङ्गित्वेन उद्देश्यस्य अध्यापनस्य तत्फलस्य आचार्यकस्य च कर्तृगतत्वेपि तस्य अध्यापनांगतया द्वारभूत उपनयनजन्य संस्कारस्य अकर्तृगतत्वात् आत्मनेपदमुपद्यते इति चेन्न। ये वादिना इदानीम् आशंक्यते अध्यापनांगतायां द्वारभूत उपनयनजन्य संस्कारस्य अकर्तृगतत्वात्। अकर्तृगतत्वं कुतस्मात् कतः? स्वरितं यत् इत्यनेन यत् कर्तृगतत्वं यत् साधितं तत्र कर्तृगतत्वेपि उपनयनजन्य संस्कारस्य अकर्तृगतत्वं भवति। वादिना एवं प्रत्याक्षेपते यद्यपि तत्फलकस्य आचार्यकस्य कर्तृगतत्वम् अपि भवति तथापि अध्यापनांगतया द्वारभूत उपनयनजन्य संस्कारस्य अकर्तृगतत्वयोरेव पदव्यवस्था तत् आत्मनेपदम् उपपद्यत इति चेत् न यत्प्रधानं फलमुष्य क्रियाम् आरम्भः कर्तृगतत्वयोरेव पदव्यवस्था प्रकरण विषयत्वात्। यस्य कर्तृगतत्व अकर्तृगतत्व इत्यस्य निर्णयः प्रकरणानुसारी एव भवति। एतावता विरमामः। ओम धवलनलिनराजत् ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधत मुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे।
पद्मपादो विश्वरूपः हस्तामलगत्रोटकौ अद्वैत दीक्षा गुरवः साचार्याः पंचपान्तु माम्। नारायण प्रणमामि प्रणमामि। नारायण।